ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयप्राप्तिनिमित्ताय नमः सोमार्धधारिणे। सर्वमेतद्विजानीयान् मन्त्राणामपि कीलकम् सोऽपि क्षेममवाप्नोति सततं जप्य तत्परः। सिद्धन्त्युच्चाटनादीनि कर्माणि सकलान्यपि एतेन स्तुवतां देवीं स्तोत्रवृन्देन भक्तितः। न मन्त्रो नौषधं तस्य न किञ्चिदपि विद्यते विना जप्येन सिद्धेत्तु सर्वमुच्चाटनादिकम्। समग्राण्यपि सेत्स्यन्ति लोकशङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम्। स्तोत्रं वै चण्डिकायास्तु तच्च गुह्यं चकारसः समाप्नोति सुपुण्येन तां यथावन्निमन्त्रणाम्। सोऽपि क्षेममवाप्नोति सर्वमेव न संशयः। कृष्णायां वा चतुर्दश्यामष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति। इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलां विधायैनां चण्डीं जपति नित्यशः। स सिद्धः स गणः सोऽथ गन्धर्वो जायते ध्रुवम्। न चैवापाटवं तस्य भयं क्वापि न जायते। नापमृत्युवशं याति मृते च मोक्षमाप्नुयात्। ज्ञात्वा प्रारभ्य कुर्वीत ह्यकुर्वाणो विनश्यति। ततो ज्ञात्वैव सम्पूर्णमिदं प्रारभ्यते बुधैः। सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जप्यमिदं शुभम्। शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत्। ऐश्वर्यं तत्प्रसादेन सौभाग्यारोग्यमेव च। शत्रुहानिः परो मोक्षस्तूयते सा न किञ्जनैः। चण्डिकां हृदयेनापि यस्मरेत् सततं नरः हृद्यं काममवाप्नोति हृदि देवी सदा वसेत्। अग्रतो मुं महादेव कृतं कीलकवारणं निष्कीलं च तथा कृत्वा पठितव्यं समाहितैः। इति कीलकस्तवः समाप्तः।